समर्पयामि नमः ओम ऐं ह्रीं श्रीं लं लकिमा श्री बालिकां पूज्यामि समर्पयामि नमः सर्वविद्यावनी मुद्रास्त्रि श्री बालिकां पूज्यामि समर्पयामि नमः श्री ललिता महात्रिपुरसुन्दरी श्री बालिकां पूज्यामि समर्पयामि नमः धूपं दीपं नैवेद्यं नीराञ्जनम् भक्त्या समर्पये तुभ्यं भक्त्यावरणार्चनम् ॐ ऐं ह्रीं श्रीं शुद्धयोगिनी मयूकैः तृतीयावरणदेवता सहितायै श्री ललिता महात्रिपुरसुन्दरी पराभट्टारिकायै नमः योनिमुद्रयां प्रणमेत् ॐ ऐं ह्रीं श्रीं ह्रीं क्लीं सः सर्वशम्भोक्षणचक्राय नमः ॐ अनङ्गक्षुमादेवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गमेखलादेवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गदानतादेवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गमदनाधुरादेवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गरेखादेवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गवेदिनी देवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गाक्षादेवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ अनङ्गकमलालिनी देवी श्री बालिकां पूज्यामि समर्पयामि नमः पुष्पाञ्जलिः वरं ऐं ह्रीं श्रीं वेदेः बुद्धयोगिन्याः सर्वशम्भोक्षणी चक्रे समुद्राः सन्दिताः सायुधाः सपाकटाः सपरिवाराः सर्वप्रजालैः सम्पूजिताः सम्पर्चिताः सन्तुष्टाः सन्तु नमः ॐ ऐं ह्रीं श्रीं ह्रीं क्लीं सौं त्रिपुरसुन्दरी चक्रेश्वरी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ ऐं ह्रीं श्रीं महिमा सिद्धि श्री बालिकां पूज्यामि समर्पयामि नमः ॐ ऐं ह्रीं श्रीं सर्वालक्ष्मी मुद्रास्त्रि श्री बालिकां पूज्यामि समर्पयामि नमः ॐ ऐं ह्रीं श्रीं श्रीललिता महात्रिपुरसुन्दरी श्री बालिकां पूज्यामि समर्पयामि नमः धूपं दीपं नैवेद्यं नीराञ्जनम् अभीष्टसिद्धिमेदेहि शरणागत वक्षले भक्त्या समर्पये तुभ्यं तृतीयावरणार्चनम् ॐ ऐं ह्रीं श्रीं बुद्धयोगिनी मयूकैः तृतीयावरणदेवता सहितायै श्री ललिता महात्रिपुरसुन्दरी पराभट्टारिका श्री बालिकां पूज्यामि समर्पयामि नमः योनिमुद्रां प्रणमेत् ॐ ऐं ह्रीं श्रीं ऐं ह्रीं सः सर्वसौभाग्यदायकचक्राय नमः ॐ सर्वशम्भोक्षिणी भक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वविद्याविनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वकष्टिनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वहारिणी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वसंभोगिनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वसंभोगिनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वगम्भीरिणी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्ववसंकरी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः सर्वरञ्जनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वात्मिनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वार्थदायिनी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वपति पूरणी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वमन्त्रमयी शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वसंसरे शक्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ ऐं ह्रीं श्रीं वेदेः संवर्धया योगिन्या सर्वसौभाग्यदायकचक्रे समुद्राः सन्निधित्या सायुधाः सवाहनाः सपरिवाराः सर्वपूजालैः सम्पूजाः सन्तु नमः ॐ ऐं ह्रीं श्रीं ह्रीं सौभः त्रिपुरवासिनी चक्रेश्वरी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ ऐं ह्रीं श्रीं उच्चास्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वविशन्दरी मुद्रास्ति श्री बालिकां पूज्यामि समर्पयामि नमः ॐ ऐं ह्रीं श्रीं ललिता महात्रिपुरसुन्दरी श्री बालिकां पूज्यामि समर्पयामि नमः धूपं दीप्यं नैवेद्यम् अभीष्टसिद्धिमेदेहि शरणागतवक्षले भक्त्या समर्पये तुभ्यं तृतीयावरणार्चनम् ॐ ऐं ह्रीं श्रीं संवर्धयोगिनी मयूभागे तृतीयावरणदेवता सहितायै श्री ललिता महात्रिपुरसुन्दरी पराभट्टारिकायै नमः इति योनिमुद्रां प्रणमेत् ॐ ऐं ह्रीं श्रीं हं सः सर्वदाप्त शातकचक्राय नमः पुष्पाञ्जलिः ॐ सर्वसिद्धिप्रदा देवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वत्र प्रदा देवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वप्रियङ्करी देवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वमङ्गलकारिणी देवी श्री बालिकां पूज्यामि समर्पयामि नमः ॐ सर्वगा
ओम सर्वागम सुंदरी देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्व सौभाग्यी रागिनी देवी श्री बालिकां पूज्यामि तर्पयामि नमः पुष्पांजलिः ओम ऐन्द्रीं श्री मेधेः कुलादीक्षण योगिन्याः सर्वार्थ साधक चक्रे समुद्राः ससिद्ध्याः शायुकाः सवाहनाः सविवाराः सर्वोपचारैः सम्पूजिताः संतुष्टाः सन्तु नमाः सर्वसिद्धिप्रदाय पुरतः ओम ऐं ह्रीं श्रीं ह्रीं ह्रीं ह्रौं त्रिपुरा श्री चक्रेश्वरी श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं वं वशिष्ठ सिद्धि श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वविघ्नी सिद्धि श्री मुद्रा सिद्धि श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं श्री ललिता महात्रिपुर सुंदरी कलापट्टारिका श्री बालिकां पूज्यामि तर्पयामि नमः धूपं दीपं नैवेद्यम् शरणागतवक्षरे भक्त्या समर्पयेयुज्यं पंचमावरणार्चनम् ओम ऐं ह्रीं श्रीं कुलादीर्णयोगिनी मधुकैः पंचमावरणदेवता सहिताभि श्री ललिता महात्रिपुर सुंदरी परापट्टारिकायै नमः योनिमुद्रणां प्रणमेत ओम ऐं ह्रीं श्रीं सर्वरक्षकाय नमः ओम सर्वज्ञानदेवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वसिद्धि देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वेश्वरी प्रदा देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वज्ञानी देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वज्ञानी आश्री देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वदार स्वरूपा देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वकामहरा देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वानंदमयी देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वरक्षक स्वरूपिणी देवी श्री बालिकां पूज्यामि तर्पयामि नमः ओम सर्वविघ्नप्रदा देवी श्री बालिकां पूज्यामि तर्पयामि नमः हे निगर्भयोगिन्य सर्वारक्षकरे चक्रसमुद्राः संसिद्ध्याः शामिलाः सवाहनाः सविवाराः सजोजारेति सम्पूजिताः सन्तिलाः सन्तुष्टाः सन्तु नमः ओम ऐं ह्रीं श्रीं ह्रीं ह्रीं ह्रौं रुद्रमालिनी चक्रेश्वरी श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं वं वाराग्न्य सिद्धि श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं वं सर्व महाकुशा पुत्रा सिद्धि श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं श्री ललिता महात्रिपुर सुंदरी श्री बालिकां पूज्यामि तर्पयामि नमः ओम नैवेद्यम् अभीष्टमे सिद्धिं शरणागतवक्षरे भक्त्या समर्पयेयुज्यं सततमावरणार्चनम् ओम ऐं ह्रीं श्रीं निगर्भयोगिनी मयूरैः षष्ठमावरणदेवता सहितायै श्री ललिता महात्रिपुर सुंदरी परापट्टारिकायै नमः ओम ऐं ह्रीं श्रीं ह्रीं ह्रीं सौं सर्वरोगकरचक्राय नमः ओम वशिनी वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः ओम कामेश्वरी वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः वर्धिनी वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः विमला वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः अरुणा वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः देवी वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः सर्वेश्वरी वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः गौरिणी वाग्देवता श्री बालिकां पूज्यामि तर्पयामि नमः हे देहे रकस्य योगिन्याः सर्वरोगहरे चक्रे समुद्राः सन्निध्याः शायुकाः सवाहनाः सविवाराः सर्वोपचारैः सम्पूजिताः सन्तुष्टाः सन्तुष्टाः सन्तु नमः वसिष्ठिप्रदा ओम ऐं ह्रीं श्रीं ह्रौं त्रिपुरा सिद्धि चक्रेश्वरी श्री बालिकां पूज्यामि तर्पयामि नमः ओम मुक्ति सिद्धि श्री बालिकां पूज्यामि तर्पयामि नमः सर्वे ऐचर्य श्री मुद्रा सिद्धि श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं श्री ललिता महात्रिपुर सुंदरी परापट्टारिका श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं धूपं दीपं नैवेद्यम् अभीष्ट सिद्धिमेदेहि शरणागतवक्षरे भक्त्या समर्पयेयुज्यं सप्तमावरणार्चनम् ओम ऐं ह्रीं श्रीं रकस्य योगिनी मयूगैः सप्तमावरणदेवता सहितायै श्री ललिता महात्रिपुर सुंदरी परापट्टारिकायै नमः योनिमुद्रणां प्रणम्य ओम बाणशक्ति श्री बालिकां पूज्यामि तर्पयामि नमः ओम धनुशक्ति श्री बालिकां पूज्यामि तर्पयामि नमः ओम वासशक्ति श्री बालिकां पूज्यामि तर्पयामि नमः ओम अंकुशशक्ति श्री बालिकां पूज्यामि तर्पयामि नमः ओम ऐं ह्रीं श्रीं ह्रीं क्लीं सह सर्वसिद्धिप्रदचक्राय नमः पुष्पांजलिः ओम महाकामेश्वरी श्री
पादुकां पूजयामि तर्पयामि नमः ओम महावत्सेश्वरी श्री पादुकां पूजयामि तर्पयामि नमः ओम महामुखमालिनी श्री पादुकां पूजयामि तर्पयामि नमः ओम महात्रिपुरासुन्दरी श्री पादुकां पूजयामि तर्पयामि नमः ओम ऐं श्रीं मेदेः अतिरगस्य योगिन्याः सर्वसिद्धिप्रदे चक्रे समुद्राः ससिद्ध्याः सायुधाः साधनाः सपरिवाराः सर्वोपचाराणि सम्पूजिताः संरक्षिताः सन्तुष्टाः सन्तु नमः कामेश्वरी पुरतः ॐ ऐं ह्रीं श्रीं ह्रीं शंसः त्रिपुराम्बा चक्रेश्वरी श्री पादुकां पूजयामि तर्पयामि नमः ॐ ऐं ह्रीं श्रीं चामुण्डी श्री पादुकां पूजयामि तर्पयामि नमः ॐ ऐं ह्रीं श्रीं सर्वसिद्धि सर्वबीजमुद्रा श्री पादुकां पूजयामि तर्पयामि नमः ॐ ऐं ह्रीं श्रीं ललिता महात्रिपुरसुन्दरी वरापट्टारिका श्री पादुकां पूजयामि तर्पयामि नमः धूपं दीपं नैवेद्यं नमस्तमे श्री पादुकां पूजयामि तर्पयामि नमः